परमात्मने नमः। अथ त्रयोदशोऽध्यायः। क्षेत्रक्षेत्रज्ञविभागयोगः। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोः ज्ञानं यत्र ज्ञानं मतं मम तत्क्षेत्रं यजयादृश यद्विकार्य तश्चैव तस्योर्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्वदानीतं छन्दोभिर्विधिपृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्निश्चयैः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छा द्वेषसुखं दुःखं सङ्घातश्चेतनाकृतिः एतत्क्षेत्रं समासेन सविकारमुदाहृतम् अमानितमदमिश्रितम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मनिग्रहः इन्द्रियार्थेषु वैराग्यम् अहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् असद्दृढनिश्चयः पुत्रदारादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु वैचानन्ययोगेन भक्तिरव्यभिचारिणी विवेकदेशसेवितम् अर्धविधसंसदि अचारज्ञाननित्यर्थम् तत्ज्ञानदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं वेदतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा कृतमश्नुते अनादिमत्परं ब्रह्म न सत्सन्नासुच्यते सर्वधर्माणि पादं सर्वदोषिणोपमं सर्वत्र लोके सर्वमावृत्य सर्वेन्द्रियगुणाभासं सर्वेन्द्रियव्यवहितं असक्तं सर्वभूतैव निर्गुणगुणभूतं च बहिर्गतश्चूडानाम् अचलं चरमेव च सूक्ष्मभावज्ञेयं दूरस्थं चान्तिके च अविभक्तञ्चभूतेषु विभक्तकलमस्तं भूतवर्तुलितज्ञेयं रसिष्णुप्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं विदिशतशिष्टितम् इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विजयानि उपावसि विकारां च गुणां चैव विधिप्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतुप्रकृतिरुच्यते पुरुषसुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषप्रकृतिस्थो हि भुक्ते प्रकृतिजान् गुणान् कारणं गुणसम्भूस्य सदसद्योनिजन्मसु उपद्रष्टानुमन्त्रा भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः एवं वेत्ति पुरुषं प्रकृतिर्जगमयसः सर्वदा वर्तमानोऽपि न स भूयो विजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये देवतानन्तः श्रुत्वानेन उपासते तेऽपि चातिरन्त्येव रुचिं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं सावरजङ्गमं क्षेत्रक्षेत्रस्य संयोगः तद्विद्यदर्शव समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यति विनश्यन्तं पश्यति न पश्यति समं पश्यन्ति सर्वत्र सममस्ति महेश्वरं न हि संज्ञानमात्मनं ततो याति पराङ्गतिं प्रवृत्त्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकारणं न पश्यति यदा भूतभवद्भावम् एकः समं पश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वानि ब्रह्मत्वा परमात्मायः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यदा सर्वगतं साक्षात् आकाशं नोपलिप्यते सर्वतो विशता देहे यदा प्रकाशयत्येकः कृष्णं लोकमिमं रविः क्षेत्रक्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम्
అంతరం జ్ఞానచక్షుషా భూతప్రకృతిమోక్షం చ ఏ విదుర్యాతి తే పరం. ఓం తత్సదితి. శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే క్షేత్రజ్ఞ విభాగ యోగో నామ త్రయోదశోऽధ్యాయः. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ. అహం త్వా సర్వపాపేభ్యః మోక్షయిష్యామి.